उपनयनं कः करोति इत्यस्मिन् विषये वृद्धवासिष्ठः एवं वदति। पिता पितामहो भ्राता ज्ञातयः गोत्रज अग्रजाः उपनयनकर्तारः पूर्वाभावे परस्परः इति वर्तते। यद्यपि यदि पिता भवति स एव स्वपुत्रं प्रति उपनयनं करणीयम्। यदि सः न भवति तर्हि पितामहः कर्तुं शक्यते। सोऽपि नास्ति चेत् अग्रजः कर्तुं शक्यते। अनन्तरं ज्ञातयः, अनन्तरं स्वगोत्रे उत्पन्नाः ये ज्येष्ठाः सन्ति ते उपनयनं कर्तुम् अधिकारिणः भवन्ति। पूर्वपूर्वेभ्यः उत्तरत्र ये उक्ताः अधिकारिणः तेषां विशेषरूपेण अधिकारो भवति। एवञ्च पूर्वपूर्वाणाम् अभावे एव उत्तरत्र विद्यमानानाम् उपनयनं कर्तुम् अधिकारः भवति इत्यर्थः। अर्थात् यदि पिता न भवति तर्हि पितामहः इत्येवं रूपेण। बोधायनः एवं वदति। जातकर्मादि संस्कारे पिता श्रेष्ठतमः स्मृतः अभावे स्वकुलिनः स्यात् बान्धवो अन्यत्र अन्यगोत्रजः आर्यावर्तसमुद्भूतस्तस्याभावे सुसूत्रकः ब्राह्मणः सर्वाणां श्रोत्रियो वा स्ववर्णजः गृहस्थः सर्ववर्णेषु श्रेष्ठ इत्यभिधीयते। अभार्यस्त्वधमोऽग्नेय उपकुर्वाण नैष्ठिकौ आचार्यौ मध्यमौ ज्ञेयौ सगोत्रौ ज्ञातिनावपि वानप्रस्थयतीनां तु कर्तृत्वं नेष्यते सदा एवमुक्तम्। अर्थात् उपनयनकर्ता कः इत्यस्मिन् विषये बोधायनस्य अयमभिप्रायः। उपनयनसंस्कारं कर्तुं यदि पिता भवति तर्हि अत्यन्तं समीचीनम्। स एव उत्तमः श्रेष्ठः, तस्यैव अधिकारे प्राथम्यं वर्तते। यदि पिता न भवति तर्हि तस्मिन् कुले यः संस्कारकर्ता भवति सः कर्तुं शक्यते इत्युच्यते। यदि सोऽपि न भवति चेत् तस्मिन्नेव गोत्रे समुत्पन्नः कश्चन बन्धुः उपनयनकर्ता भवितुमर्हति। अथवा सः बन्धुः, परन्तु एतद्वर्तते यः अस्माकं बन्धुर्भवति स तु बन्धुः पुनः अस्माकं भारतदेशे सः समुत्पन्नः स्यात्। यदि विदेशे सः समुत्पन्नो भवति तर्हि तस्य अधिकारो नास्ति। तादृशोऽपि यदि न लभ्यते तर्हि बोधायनसूत्रः इत्यादि अस्माकं सूत्रम् इति किञ्चित् भवति किल, तत्सूत्रस्य अनुनयं यः करोति सः उपनयनकर्ता भवितुमर्हति। अर्थात् सर्वेषां वर्णानाम् इति अत्र लिखितम्। गृहस्थः सर्ववर्णेषु श्रेष्ठ इत्यभिधीयते इति लिखितम्। सर्ववर्णेषु इत्यस्य अर्थः कः? ब्राह्मणः, क्षत्रियः, वैश्यः इत्येव अर्थः। शूद्रस्य उपनयनसंस्कारः निषिद्धः, शास्त्रेषु नैव कथितः। अतः द्विजातीनामेव उपनयनसंस्कारः इति वर्तते। अतः सर्वेषां वर्णानाम् इत्यस्य द्विजानाम् अर्थात् ब्राह्मणक्षत्रियवैश्यानां कृते यदि कश्चन गृहस्थः ब्राह्मणः भवति सः उपनयनकर्ता भवितुमर्हति। सः ब्राह्मणः वेदाध्ययनसम्पन्नो भवेत्, श्रोत्रियः भवेत्, अथवा तत्तद्वर्णेषु उत्पन्नाः ये पितादयः गृहस्थाः वर्तन्ते ते उपनयनकर्तारः भवितुमर्हन्ति। सर्ववर्णेषु अर्थात् द्विजातीनां पुनः ब्राह्मणक्षत्रियवैश्यानां पुनः गृहस्थाश्रमी संस्कारकर्ता भवति। एतत् अयं तु उत्तमपक्षः। उपनयनं यः करोति गृहस्थः
परन्तु तस्य गृहस्थस्य पत्नी भवेत्। यदि विदुरः भवति पत्नीविहीनः कश्चित् गृहस्थोऽपि स्यात्, परन्तु सः गृहस्थः इत्येव नोच्यते। अभार्यः गृहस्थः उपनयनकर्ता भवितुं कदापि नार्हति, तस्य अधिकारो नास्ति, सः अधमः भवति। यदि सः उपनयनं करोति चेत् स तु अधमः पक्षः इत्युच्यते। उपकुर्वाण ब्रह्मचारी अर्थात् वेदाभ्यासं समाप्य उत्तरत्र यः गृहस्थाश्रमं स्वीकरोति सः उपकुर्वाण ब्रह्मचारी इत्युच्यते। नैष्टिक ब्रह्मचारी इति अन्यः भवति। सः विद्याभ्यासं समाप्य यावज्जीवपर्यन्तम् अहं ब्रह्मचारी एव भवामि इति यः निश्चयं कृतवान् वर्तते सः नैष्टिक ब्रह्मचारी इत्युच्यते। एतयोर्मध्ये पुनः उपनयन यदि एतयोः यदि उपनयनकर्तृत्वं यदि स्वीक्रियते तर्हि ते मध्यमपक्षीयौ तौ इति ज्ञातव्यम्। यतः यद्यपि ते गृहस्थाः न, उत्तरत्र एकस्य पुनः उत्तरत्र गार्हस्थ्यम् उपलभ्यते, परन्तु अन्यस्य तु गृहस्थाश्रमः न भवत्येव। एवञ्चेत् तेषां कथं वा अधिकारः भवति? अतः यदि यः कोऽपि नास्त्येव उपनयन संस्कारः स्थगितो भवति इत्यादि कारणतः यदि उपनयनं करोति सः तर्हि स तु अधमः पक्षः इत्युच्यते। अपि च सगोत्राः ज्ञातयः उपकुर्वाणः नैष्टिकब्रह्मचारिणः एतैः यदि उपनयन संस्कारः भवति तर्हि मध्यमपक्षः इत्येव ज्ञातव्यम्। अपि च सन्यासी भवति तस्य उपनयनाधिकारो नास्ति। वानप्रस्थाश्रमी यदि भवति तस्यापि सन्यासाधिकारो उपनयन अधिकारः न भवति। तेषाम् उपनयनकर्तृत्वं नास्त्येव इति बोधायनः अब्रवीत्। आचार्यो मध्यमो ज्ञेयो सगोत्रो ज्ञातिनौ अपि वानप्रस्थयतीनां तु कर्तृत्वं निश्यते सदा। जितेन्द्रियो जितद्वन्द्वस्तपोदानपरायणः सत्यवाग् ऊर्जितप्राज्ञो मेधावी नियतश्रुतिः निस्सन्दिग्धः कुलीनश्च श्रौतकर्मणि तत्परः निग्रहानुग्रहे दक्षः सर्वदोषविवर्जितः गायत्री मन्त्रकुशलः आचार्यः सौदाहृतः। उपनयनकर्ता आचार्यः भवेत् इति उच्यते। यदि आचार्योऽपि उपनयनं कर्तुं सः शक्नोति, उपनयनकर्ता सोऽपि भवितुमर्हति, परन्तु स तु आचार्यः जितेन्द्रियः भवेत्। अपि च शीतोष्णादि द्वन्द्वसहिष्णुः भवेत्। तपः दानम् इत्यादिषु आसक्तो भवेत्। सर्वदा सत्यवक्ता स भवेत्। अपि च बलं प्राणशक्तिः देहशक्तिः तस्य भवेत्। बुद्धिमान् मेधाशक्तिसम्पन्नः नियमवान् शुचिः सः भवेत्। अपि च यत् कर्म कर्तुं सः प्रवृत्तः तस्मिन् कर्मणि तस्य संशयः न भवेत्। अपि च सोऽपि सत्कुलप्रसूतो भवेत्। वेदोक्तसंस्कारकर्मसु श्रद्धा भक्तिः तस्य भवेत्। अपि च निग्रहानुग्रहे तस्य सामर्थ्यम् अपेक्षितम्। तस्मिन्नपि सामान्य अन्यदोषाः कदाचित् भवेयुः, विशेष दोषाः तस्मिन् न भवेत्। अपि च सर्वदा गायत्री मन्त्रं जप्त्वा सामान्यरीत्या अथवा गायत्र्याः सिद्धिं सः प्राप्तो भवेत्। स एव तत्र ब्रह्मचारिणमुद्दिश्य गायत्री मन्त्रस्य उपदेशं कर्तुं सः
कुशलो भवति अर्हो भवति एतादृश गुण विशिष्टः सन् यः आचार्यः स एव उपनयनं कर्तुं समर्थो भवति यदि पिता पितामहः इत्यादयः ज्ञातयः न भवन्ति तर्हि आचार्यः एव उपनयनकर्ता भवितुमर्हति इति आचार्यस्य एतानि लक्षणानि अत्यन्तम् आवश्यकानि इत्युच्यते। शिष्यस्य लक्षणं चापि वृद्धगर्गः समब्रवीत् कुलद्वये ततोत्सन्ने प्राप्ते गर्भाष्टमे वटुः मौञ्जीबन्धनकर्मार्थं स्वशाखाध्यायिनं द्विजं सगोत्रप्रवराः नो चेत् आश्रयेत् अन्यगोत्रजम् इति उच्यते। अत्र वृद्धगर्गाचार्यः एतद्वदति आचार्यः उपनयनकर्ता भवितुमर्हति पूर्वोक्तानि लक्षणानि तस्मिन् भवेयुः अपि च यः शिष्यः उत्तरत्र ब्रह्मचारी भवति उपनयन संस्कारं यः स्वीकरोति उपनयनक्रियायाः कर्मभूतो यः भवति तस्य लक्षणं किम् इति उच्यते। सः ब्राह्मणकुले समुत्पन्नः वटुः स्यात्। सः स्वपितृपक्षे अथवा तद्वंशे अथवा मातृवंशे अथवा तत्र यदि नाशः स्यात् पितृवंशः मातृवंशः यदि नाशं यदि वंशः यदि नष्टो भवेत् तर्हि गर्भात् अष्टमे वर्षे प्राप्ते मौञ्जीबन्धनम् अर्थात् उपनयन संस्कारः तत्संस्कारार्थं स्वशाखाध्ययनं यः आचार्यः कृतवान् वर्तते अपि च पूर्वोक्तलक्षणवान् यः आचार्यो वर्तते द्विजः तम् आचार्यं समाश्रयेत् सः उपनयनकर्ता भवितुम् अर्हति। स्वगोत्रस्य स्वप्रवरस्य यदि आचार्यः कुत्रापि यदि न लभ्यते तर्हि अन्यगोत्रस्य अन्यप्रवरस्य आचार्यं समाश्रयेत् इति वृद्धगर्गाचार्यः वदति। एवञ्च उपनयनकर्तारः के भवन्ति इत्यस्मिन् विषये एतावत्पर्यन्तं निरूपणम् अस्माभिः कृतम् इत्युच्यते। अनन्तरं यदि मूकः भवति ब्रह्मचारी उन्मत्तः भवति एतेषाम् उपनयनसंस्कारः वर्तते वा न वा इत्यस्मिन् विषये शास्त्रस्य अभिप्रायः कः इति इदानीम् उच्यते। स्मृतिरत्नः इति कश्चन ग्रन्थः तत्र षण्डान्धबधिरस्तब्ध जड गद्गद पंगुषु कुब्जवामन रोगार्थ शुष्कांगि विकलांगिषु मत्तोन्मत्तेषु मूकेषु शयनस्तेन्द्रिये ध्वस्तपुंखेषु चैतेषु संस्कारास्युः यथोचितम् इति वर्तते। कश्चन षण्डः वर्तते अन्धः बधिरः स्तब्धः जडः गद्गदवान् गद्गदः पंगुः कुब्जः वामनः रोगार्तः शुष्कांगिः विकलांगिः इति एतेषां षण्डो नाम मनपुंसकः अन्धः काणः इत्यर्थः अपि च बधिरः यः श्रोतुं न शक्नोति सः अपि च जडः इत्यस्य सः किमुच्यते मूर्खः सः जडः तस्य ज्ञानमेव न जायते यद्यदपि उच्यते तत् तस्य अर्थज्ञानं तस्य न भवति। अतः सः अकुशलः इत्यर्थः। अपि च कौशल्यविहीनः गद्गदः इति वर्तते। वचने यदि स्खालित्यं भवति सः
अपि च पंगुः पंगुः इत्यस्य पादादि अवयवेषु न्यूनतावान् भवति अपि च वामनः भवति रोगपीडितः एतादृश शुष्काङ्गः अङ्गहीनः मद्यपानादिभिः उन्मत्तः कश्चित् मूकेषु अपि च सः उन्मत्तः अपि च मूकेषु शयनस्थे निरिन्द्रियः सर्वदा निद्रां यः करोति सः शयनस्थः इत्युच्यते निरिन्द्रियः अर्थात् वीर्याभाववान् इत्यर्थः अर्थात् षण्ड इत्येव पुङ्कः इति वर्तते ब्राह्मणत्वस्य यत् चिह्नं भवति तद्विहीनः एतेषां कृते किं संस्कारः भवितुमर्हति वा इति चेत् पूर्णरूपेण उपनयन संस्कारं तान् उद्दिश्य कर्तुमेव न शक्यते यतः गायत्री मन्त्रस्य उपदेशः क्रियते चेत् सः प्रतिवक्ता भवेत् तत् श्रुत्वा पुनः तन्मन्त्रस्य पुनरुच्चारणं कुर्यात् सः कर्तुमेव सामर्थ्यं यदि न भवति तर्हि किं कर्तव्यम् सः मूकः भवति बधिरः भवति सः कथं वा गायत्री मन्त्रं पुनरुच्चरेत् सः उच्चारयितुं नैव समर्थो भवति तदानीं किं करणीयम् संस्कारः आवश्यकः इत्युच्यते इति चेत् यावत् संस्कारं कर्तुं शक्यते तादृश व्यक्तीः उद्दिश्य तावान् संस्कारः तेषां कृते कर्तुं शक्यते उपनयन संस्कारः एव उपनयन संस्कारे बहूनि कर्माणि भवन्ति तत्र यावत् कर्तुं शक्यते तावत् करणीयम् अतः उपनयन संस्कारे यानि कर्माणि विहितानि वर्तन्ते तेषां सर्वेषां कर्मणां तत्र प्रयोगः इति नास्ति नियमः इत्युच्यते यतः तदेव उच्यते मूकोन्मत्तो न संस्कार्यौ इति केचित् प्रचक्ष्यते कर्मस्वनधिकाराच्च पातिथ्यं नास्ति वा तयोः तदपत्यं तु संस्कार्यम् अपरे त्वाहुरन्यथा इति इति कश्चन बधिरः भवति मूकः भवति तेषां कृते कर्माधिकारः एव नास्ति यतः गायत्रीं वक्तुं यदि सामर्थ्यमेव तेषां नास्ति तर्हि उपनयन संस्कारेण किं प्रयोजनम् इति विभाव्य उन्मत्तः भवति तस्य किं प्रवर्तते इत्येव न ज्ञायते तस्य सः किमपि कर्तुं नैव समर्थः प्रातःकाले सन्ध्यावन्दनं करणीयम् इत्युच्यते चेत् न ज्ञायते एव तस्य तदानीं किं कर्तुं शक्यते अतः तेषां कृते उपनयन संस्कारेण उत्तरत्र किं प्रयोजनम् इति सन्देहः प्रश्नः विकल्पः जायते अतः केचन वदन्ति अन्धस्य बधिरस्य उन्मत्तानां संस्कारः मास्तु इति वदन्ति यः मूकः भवति यः उन्मत्तः भवति तस्य कर्म करणमेव न ज्ञायते कर्माधिकारः एव नास्ति अतः संस्कारैः ते यदि संस्कृताः न भवन्ति तर्हि किं पतिताः भवन्ति वा नैव पतिताः भवन्ति यतः संस्कारं कर्तुं न शक्यते संस्कार यतः तेषां तादृश सामर्थ्यं नास्ति परन्तु पतिताः इति न भवन्ति ते इति कश्चन अभिप्रायः कस्मिंश्चित् पक्षे अयम् अभिप्रायो वर्तते यतः कर्माधिकार अभावादेव तेषां
पतितत्वं भवति इत्यपि केचन वदन्ति। अपि च मूकः उन्मत्तः यदि उत्पद्यते तर्हि तेषां कृते संस्कारः भवति वा न वा इति इत्यस्मिन् विषये संस्कारः करणीयः इति केचन वदन्ति। अतः केषाञ्चित् अभिप्रायं पुरस्कृत्य पतितानां मूकानां उन्मत्तानां पातित्यं भवेत् इति दृष्ट्या तेषां संस्कारः न भवेत्। परन्तु इदानीं प्रचलितं प्रकृतं स्वीकृत्य मूकानां कृते उन्मत्तानां कृते ब्राह्मणादिवर्णेषु यदि उत्पन्नाः भवन्ति तेषां कृते उपनयन संस्कारः इदानीं क्रियते। इदानीं तथा संप्रदायो वर्तते। अतः यद्यपि मूकानां कृते किं करणीयम् इति विचारणीयमेव। नैव अस्माभिः यदुच्यते तत् श्रोतुमेव सः नार्हति। एवञ्चेत् गायत्री उपदेशः कथं भवितुम् अर्हति इति प्रश्नः जागर्ति। अतः इदानीं किं क्रियते, तान् उद्दिश्य अपि संस्कारः क्रियते। तेऽपि द्विजाः इति परिगणिताः लोके। कालक्रमः एवं वर्तते। कदाचित् धनवन्तः भवन्ति केचन, तदानीं ते बलात् उपनयन संस्कारं कुर्वन्ति। परन्तु अन्यत्र एवं कदाचित् उच्यते, किञ्चित् सम्भाषणं कर्तुं ध्वनिं बहिः प्रक्षेप्तुं यदि कश्चित् समर्थो भवति तर्हि यदि सन्मुहूर्ते अर्थात् उत्तमे मुहूर्ते यदि उपनयन संस्कारः क्रियते तम् उद्दिश्य तस्य मुहूर्तस्य सामर्थ्येन उत्तम मुहूर्ते सः जातः। अतः द्विजः इत्युच्यते। द्विवारं जायते इति द्विजः। एकात्पत्तिर्भवति मातुः गर्भात् बहिरागमनकाले, अनन्तरं द्वितीया उत्पत्तिः श्रूयते उपनयन संस्कारानन्तरम्। अतः उत्तमे मुहूर्ते यदि उपनयन संस्कारः क्रियते तर्हि सः उत्तमे मुहूर्ते सञ्जातः। एवञ्च मुहूर्तम् अत्यन्तं समीचीनं यदि भवति तर्हि अस्माकं मनसः उपरि विशेषरूपेण कश्चन प्रभावः आविर्भवति। तेन प्रभावेण किं भवति, भगवदनुग्रहेण तस्य कदाचित् वाक्सम्पत् उपलभ्येत। तस्य रोगादिकं यदि भवति सतुरोगः नष्टो भवति, निरोगी भवति कदाचित् इति दृष्ट्या उपनयन संस्कारम् अस्मिन् काले कुर्वन्ति। ब्राह्मण्यां ब्राह्मणात् जातो ब्राह्मणस्तु श्रुतेर्बलात् कर्मस्वनधिकारेऽपि संस्कारार्ह इति स्मृतः। मुकोन्मत्तादि संस्कारे त्वाचार्य सर्वमाचरेत्। सुमुहूर्ते निरीक्षेत गायत्रीं स्पृश्य वा जपेत्। मुकान्धादिशुचोद्वाहे कन्यास्वीकरणं विना, पाणिग्रहं विना, सप्त पदाधिक्रमणं विना विप्रेण कारयेत् सर्वं पङ्गो सप्तपदान्यपि। एवमुच्यते। ब्राह्मण स्त्रियां ब्राह्मणेन समुत्पन्नः सः ब्राह्मण जातिः इति भवति।
श्रुतिः एवमेव वदति। तादृशः पुरुषः अपि यदि मूकः भवति, उन्मत्तः भवति, अकुशलः भवति, तर्हि तस्य यद्यपि कर्माधिकारः न भवति, तथापि यथा योग्यं सः संस्कारं प्राप्तुमर्हति इति उच्यते। अनन्तरं यदि मूकः, उन्मत्तः, अंगविकलः, तस्य उपनयनं संस्कारः, विवाह संस्कारः यदि भवति, तर्हि तस्मिन् संस्कारे सः कर्तुमेव न समर्थो भवति। यद्यत् तत्र पुरोहितेन अथवा आचार्येण यद्यदुच्यते तत्र तत्सर्वं कर्तुं सः समर्थो न भवति। तदानीं किं करणीयम् इति चेत् सः आचार्यः एव तत्सर्वं कुर्यात् इत्युच्यते। सुमुहूर्ते संस्कारं सर्वं संस्कारम् अपि प्रपूर्य अनन्तरं तमग्रतो उपविश्य तमेव पश्येत्। अयमेव तस्य संस्कारः इति उपनयन संस्कारेऽपि मूकादीनां स्पृष्ट्वा गायत्री मंत्रस्य जपः करणीयः। गायत्रीम् आचार्यः एव वदेत्, सः वक्तुं समर्थो न भवति। प्रतिवचनं तस्मात् नैव आगच्छति, प्रति उच्चारणं कर्तुं सामर्थ्यं तस्मिन् नास्ति। कथं वा गायत्री उपदेशः इति वर्तते। अतः तं मूकं बधिरं स्पृष्ट्वा आचार्यः एव उच्चस्वरेण गायत्रीं वदेत् अथवा उपांशु वदेत्। सः गायत्री जपं सः एव करोति, आचार्यः एव कुर्यात् इति उच्यते। अन्धः, मूकः, उन्मत्तः इत्यादीनां विवाहेषु कथम् अवस्था, तदानीं सर्वं कञ्चित् ब्राह्मणम् आहूय तन्मुखेन एतत् सर्वं कर्तुं शक्यते। कन्यास्वीकारः इति वर्तते, पाणिग्रहणं भवति, सप्तपदी इत्यादिकं भवति, माङ्गल्यबन्धनं, लाजहोमः इत्यादि वर्तते। तदानीं किं करणीयम्? ब्राह्मणमाहूय ब्राह्मणं प्रति कन्यायाः दानं कर्तुं शक्यते वा? पाणिग्रहणं किं ब्राह्मणः स्वीकरोति वा? सप्तपदीं कर्तुं कन्यास्वीकारः, पाणिग्रहणं, सप्तपदी, माङ्गल्यबन्धनं, लाजहोमः इत्यादिकं मूकस्य प्रतिनिधित्वेन रूपेण किं ब्राह्मणः करोति वा? तथा कर्तुं शक्यते वा भोः? यदि तथा करोति ब्राह्मणः तस्यैव विवाहः स्यात्। तस्य मूकस्य विवाहः इति यः कोऽपि नैव वदति। अतः एतत् सर्वं ब्राह्मणः न कुर्यात् इत्युच्यते। एतत् सर्वं न करणीयम्। होमादिकं यद्वर्तते तदानीं पुनः तद् ब्राह्मणद्वारा तत्सर्वं कर्तुं शक्यते। कन्यास्वीकरणम् इत्यादिकं ब्राह्मणः न कुर्यात् प्रतिनिधित्वेन रूपेण। यावत् शक्यम् अङ्गानां दर्शनं, स्पर्शनम् इत्यादि रीत्या संस्काराः तत्र करणीयाः। यदि मूकः भवति तर्हि तेनापि यावत् कर्तुं शक्यते सः, यावत् कर्तुं सः अनुमन्यते तावत् करणीयं भवति। यदि कश्चित् विवाहं प्राप्नोति, तस्य पादाभावः, उभयोरपि पादयोः हीनता अर्थात् पङ्गुः सः, पादः एव नास्ति, तदानीं विवाहारसंस्कारसन्दर्भे सप्तपदी इति वर्तते, तत् कथं कर्तुं शक्यते इत्यादि प्रश्नाः समुद्भवन्ति। अतः तस्मिन् प्रसङ्गे तं स्वीकृत्य कश्चित् ब्राह्मणः सप्तपदीं कर्तुं शक्यते, तावदेव, अन्यत् सर्वं न सम्भवति इति उच्यते। एवञ्च बधिरमूकानाम् उन्मत्तानां विषये उपनयनसंस्कारः कथम्
इत्ययं विषयः समाप्तिं गतः। हरये नमः।